श्रीगुरुभ्यो नमः। शङ्करं शङ्कराचार्यं केशवं बादरायणं सूत्रभाष्यकृतौ वन्दे भगवन्तौ पुनः पुनः। विवेकचूडामणिः एतत् कोर्स् अद्य आरभ्य 6 मासान् यावत् चाल्यते। वेदविज्ञानशोधसंस्थानम् एवं कर्नाटकसंस्कृतविश्वविद्यालयः इति द्वाभ्यां संस्थाभ्यां सहयोगेन इदं कोर्स् आरब्धम्। अस्मिन् कोर्स् मध्ये भगवत्पादश्रीमच्छङ्कराचार्यैः विरचितः यः ग्रन्थः विवेकचूडामणिः इति तस्य पाठः क्रियते। यद्यपि कैश्चित् अयं ग्रन्थः न श्रुतः स्यात्, तथापि वेदान्तमार्गे अद्वैतवेदान्तमार्गे अयं ग्रन्थः अत्यन्तं प्राशस्त्यं भजते। यतः शङ्कराचार्याः अस्माभिः विदितमेव, शङ्कराचार्याः प्रस्थानत्रयस्य बहूनां ग्रन्थानां च भाष्यं लिखितवन्तः। एवं स्वयमपि कांश्चन ग्रन्थान् विरचयामासुः। तत्र सर्वेषां वेदान्तानां, वेदान्तः नाम उपनिषदः इत्यर्थः, तेषां सारं स्वीकृत्य विवेकचूडामणिः इति विचारं निरूपितवन्तः। अतः विवेकचूडामणिः इति ग्रन्थः अत्यन्तं कठिनः अपि नास्ति, किन्तु सर्वेणापि अवगन्तुं सुलभोऽपि वर्तते। सुलभः इति कृत्वा वेदान्तानां मुख्याः विचाराः न उक्ताः वा इति शङ्का अपि मास्तु। अवश्यम् अद्भुताः प्रमुखाः सर्वेपि अंशाः अत्र निरूपिताः सन्ति। अत्र आदौ स्वस्य गुरून् गोविन्दाचार्यान् प्रणम्य परमात्मानं संस्मृत्य ग्रन्थस्यास्य आरम्भः कृतो वर्तते। अत्र ग्रन्थस्य उपलब्ध्यर्थं मया अस्माकं वाट्साप् ग्रूप् मध्ये केवलं श्लोकानां सङ्ग्रहात्मकम् एकं PDF शेर् कृतमस्ति। अस्य टीकामेकं भाष्यवत् एकां टीकां चन्द्रशेखरस्वामी भारतीतीर्थाः लिखितवन्तः सन्ति। सुन्दरतया तस्य भाष्यस्य निरूपणमस्ति। शृङ्गगिरितः तत् प्रकाशितमस्ति। तदपि भवन्तः क्रेतुमर्हन्ति। विकिपीडिया अथवा विकिसोर्स् मध्येपि तस्य उपलब्धिः वर्तते। तदपि अहं पश्चात् शेर् करिष्यामि। अद्य ग्रन्थस्य प्राथमिकं श्लोकं समग्र विवेकचूडामणेः कुत्र तात्पर्यमस्ति, कः अंशः अस्य अध्यात्रण अवगन्तव्यः इति निरूपणीयमस्ति। सः सर्वोऽपि अंशः द्वितीये श्लोके सङ्गृहीतः वर्तते। एवं श्लोकद्वयम् अद्य प्राथमिके दिने वयं पठामः, येन अस्माकं पूर्णः विवेकचूडामणि पाठः सर्वेषाम् आशीर्वादश्च अत्र भवतु इति निवेदयामि। आदौ मम गुरून् सर्वानपि आचार्यान् अहं स्मरामि। स्मृत्वा ग्रन्थस्यास्य आरम्भः क्रियते। प्रथमतया विद्यमानः श्लोकः गुरुवन्दनात्मकः। गुरुवन्दनात्मकं श्लोकम् आदौ निरूप्य तदनन्तरं ग्रन्थस्य विचारस्य आरम्भं कृतवन्तः सन्ति आचार्याः। प्रायः सर्वैः तत् PDF लब्धमिति चिन्तयामि। कृपया यदि तत् PDF नास्ति तत् सङ्गृह्णन्तु। मया प्रथमः श्लोकः अत्र PPT द्वारा दर्श्यमानः वर्तते। सर्वैः दृश्यते इति भावयामि। अहं श्लोकं मन्दतया पठामि। कृपया मनसि अथवा अन्म्यूट् कृत्वा एव
तद्भवन्तः अनुसरन्तु। सर्ववेदान्तसिद्धान्तगोचरं तमगोचरं गोविन्दं परमानन्दं सद्गुरुं प्रणतोऽस्म्यहम्। भवन्तः अन्म्यूट् कृत्वा एव पठन्तु इमं श्लोकम्। इति गुरोः गोविन्दाचार्यस्य परमात्मनश्च उल्लेखं कृत्वा नमस्कारान् समर्पितवन्तः सन्ति आचार्याः। एकं क्षणम्। आदौ विचारं निरूपयामि, अनन्तरं प्रश्नाः सन्ति चेत् पृच्छन्तु। तत्र यथा मया पूर्वमुक्तं गोविन्दाचार्याणां नमस्कारः कृतो वर्तते। अतः गोविन्दं प्रणतः अस्मि, अहं प्रणतोऽस्मि इति उक्तवन्तः। गोविन्दम् इत्यस्य विशेषणत्वेन अन्यानि पदानि योजनीयानि सन्ति। सर्ववेदान्तसिद्धान्तगोचरम्, मया पूर्वमपि यथा उक्तं वेदान्तः नाम उपनिषदः इत्यर्थः। वेदानां विभागान् अवलोकयामः चेत् संहिताः, ब्राह्मणानि, आरण्यकम्, अन्ततः उपनिषदः भवन्ति। तत्र प्राथमिकेषु विभागेषु कर्मविचारः भवति। नित्यं कर्म, नैमित्तिकं कर्म, काम्यं कर्म, एतेषां कर्मणां बोधनपूर्वकं कानि कर्माणि न कर्तव्यानि इत्यादयः अंशाः उच्यन्ते। अन्ततः उपनिषत्सु ब्रह्मपरकः मार्गः, विद्यामार्गः निरूप्यते, येन चतुर्षोऽपि पुरुषार्थेषु परमः यः पुरुषार्थः मोक्षः इत्युच्यते, तस्य प्राप्तिः स्यात्। अतः उपनिषदः ये सन्ति ते वेदान्ताः वेदानां सारं निर्णयात्मकम् अंशं स्वेषु अन्तर्भावयन्ति इति कृत्वा वेदान्ताः नाम उपनिषदः। सर्वेपि वेदान्ताः यम् अंशं निरूपयन्ति, वेदाः किञ्चित् विचारम् अस्मान् बोधयितुम् इच्छन्ति। वेदान्त दर्शने प्रमाणानि प्रसिद्धानि सन्ति। प्रत्यक्षं प्रमाणम्, अनुमानप्रमाणम्, उपमानप्रमाणम्, इत्थम् अन्यानि प्रमाणानि सन्ति। सर्वेषु अपि प्रमाणेषु अत्यन्तं निष्कृष्टं प्रमाणं भवति आगमः, अर्थात् वेदः। यदस्माभिः प्रत्यक्षादिना ग्रहीतुं न शक्यते, तादृशम् अंशम् अस्मभ्यं बोधयितुम् इच्छति। अतः वेदविषयकः कश्चन श्लोकः अस्ति। प्रत्यक्षेणानुमित्या वा यस्तूपायो न बुध्यते, येनं विदन्ति वेदेन तस्मात् वेदस्य वेदता इति। अर्थात् प्रत्यक्षप्रमाणेन वा अनुमानप्रमाणेन वा इत्थं लौकिकानि यानि प्रमाणानि सन्ति, एतैः प्रमाणैः यः अंशः अस्माभिः अवगन्तुं न शक्यते, तादृशं वस्तु बोधनार्थं वेदः प्रमाणत्वेन तिष्ठति। अतः एव वेदस्य वेदत्वम्। एवं वेदाः अस्मासु यद् नावगम्यते धर्मः अथवा ब्रह्म, एतद्द्वयं च वेदः बोधयति। तत्र कर्मकाण्डभागः कर्म बोधयति, अर्थात् धर्मं बोधयति। अवशिष्टः वेदान्तभागः अर्थात् उपनिषदः अस्मान् ब्रह्मविचारं बोधयन्ति। तथा वेदान्तानां सिद्धान्ताः ये सन्ति, तेषां सिद्धान्तानां गोचरः, अत्र श्लोके गोचरः इति शब्दः अस्ति। गोचरः इति शब्दस्य अर्थः विषयः इति। सर्वेपि वेदान्ताः यं सिद्धान्तम् उपस्थापयन्ति, तस्य सिद्धान्तस्य विषयः भवति गोविन्दरूपः परमात्मा।
स च अगोचरः। पश्यन्तु कथं वैरुध्यं सम्यक् निरूपयन्ति। सः सिद्धान्तगोचरः किन्तु अगोचरः, तम् अगोचरम्। अगोचरम् इत्यस्य अर्थः अविषयः इति। किमर्थम् अविषयः इति चेत् यथा अस्माभिः पुरतः रूपं द्रष्टुं शक्यते, पुरतः किञ्चित् घटं दृष्ट्वा अयं घटः इति वयं द्रष्टुं शक्नुमः, किन्तु पुरतः एव इदं ब्रह्म इति द्रष्टुं न शक्नुमः। किमर्थम् इत्युक्तौ अस्माकम् इन्द्रियाणां तादृशं सामर्थ्यं नास्ति। अतः इन्द्रियादीनां प्रमाणानां कृते परमात्मा विषयः न भवति इति अंशं बोधयितुं तम् अगोचरम् इति उक्तवन्तः। तथा च यः परमात्मा वर्तते, यत् परं ब्रह्म वर्तते, इदं वेदान्तसिद्धान्तैः अवगम्यते, किन्तु इन्द्रियादिभिः प्रत्यक्षादिप्रमाणैः न अवगम्यते। तादृशः परमात्मा अथवा तादृशं ब्रह्म। गोविन्दम् इति गुरोः नाम संकीर्तनं, तदग्रिमं पदमस्ति परमानन्दम्। पश्यन्तु, आनन्दः नाम सुखं। यदा अस्माकं तृप्तिः इत्यादिकं भवति तदानीं सुखम् अनुभूयते। किञ्चित् धनं मया प्राप्तव्यम् इति यदि इच्छा भवति, धनं लब्धं चेत् अस्माकम् आनन्दः भवति, किन्तु सः आनन्दः शाश्वतिकः न, सः नश्वरः। यदा सः आनन्दः लभ्यते, सः अन्येभ्यः आनन्देभ्यः अपेक्षया न्यूनः इति वा भाति। यदि धनं नष्टं भवति तदानीं सः आनन्दः अपि नश्यति। इत्थं लोके जगति प्रपञ्चे वस्तूनि आदाय यः आनन्दः अस्माकं जायते, सः परमः आनन्दः न, सः लघुरूपः। परमानन्दः कः इति चेत् परमात्मा एव। वयं यदि तैत्तिरीयोपनिषदं पश्यामः, तत्र ब्रह्मणः निरूपणं यथा करोति श्रुतिः उपनिषत्, तत्र सत्यं ज्ञानम् अनन्तं ब्रह्म, विज्ञानम् आनन्दं ब्रह्म इति बह्व्यः श्रुतयः अस्माभिः अवलोकयितुं शक्यन्ते। तत्र परमात्मनः स्वरूपमेव आनन्दः। पश्यन्तु, अत्र एकः शब्दः अस्ति, परमः आनन्दः। समासं कृत्वा परमानन्दः इति उक्तमस्ति। परमत्वम् इत्यस्य शास्त्रे अपि किञ्चित् लक्षणं वदन्ति। क्षयशून्यत्वे सति क्षयशून्यत्वम् इति, निरतिशयत्वे सति क्षयशून्यत्वम् इति लक्षणं वदन्ति। कः अभिप्रायः इति चेत्, यस्य आनन्दस्य प्राप्तेः अनन्तरम् इतोपि किञ्चित् उत्कृष्टम् अस्ति इति नास्ति। यद् अस्माकं कृते लब्धं चेत् पुनः तस्य क्षयः नास्ति। लोके यत्किञ्चित् अस्माभिः लभ्यते तस्य नाशो वा भवति, ततः अपेक्षया अन्यत् किञ्चित् अधिकं वा भवति, किन्तु परमात्मा लाभः यः अस्ति, तत्र यः आनन्दः सः परमः वर्तते। तत् लब्धं चेत् तदपेक्षया उत्कृष्टम् अन्यदस्ति इत्यपि न भाति। तदेकदा लब्धं चेत् ततः अस्माकं प्रच्युतिः, अस्माकं ततः अपेक्षया कनिष्ठतया आगमनमपि न भवति। अतः सः परमात्मा परमानन्दः इत्युच्यते। अत्र स्वस्य गुरुः यः गोविन्दाचार्याः वर्तन्ते, ये वर्तन्ते, ते परमात्मना सह अभिन्नाः। ते अद्वैततत्त्वं साक्षात्कृतवन्तः इत्यंशं बोधयितुं शङ्कराचार्याः एनेन श्लोकेन तम् अंशं प्रतिपादयन्ति। अतः अत्र एकेनैव श्लोकेन गुरोः अपि नमस्काराः क्रियन्ते, परमात्मनः अपि नमस्काराः क्रियन्ते। तादृशं गोविन्दं परमानन्दं सद्गुरुं, गुरुः अस्माकं बाल्यतः आरभ्य लभ्यते एव, किन्तु सद्गुरुः अस्माकं पुण्यवशात् लभ्यते। सामान्यतया अस्माकम् आचार्याः लोके बहून् अंशान् अस्मान् पाठयन्ति,
येन वयम् अस्माकं जीवने अग्रे गन्तुं शक्नुमः। किन्तु अयं सद्गुरुः तादृशः यस्य कारणेन अस्माकं संसारनाशार्थं साहाय्यं भवति। अतः तादृशः गोविन्दाचार्यः सद्गुरुः। तादृशं गोविन्दं परमानन्दम् अर्थात् परमात्मरूपम् अहं प्रणतोऽस्मि, नमस्कारान् करिष्यामि इत्यंशः अस्मात् श्लोकात् अवगम्यते। इत्थं प्राथमिकेन मङ्गलश्लोकेन आचार्याः ग्रन्थस्य आरम्भे मङ्गलं कर्तव्यम् इति निरूपणं कृतवन्तः। यदा यदा ग्रन्थस्य आरम्भः क्रियते तदानीं चत्वारः अंशाः निरूप्यन्ते। अधिकारी, विषयः, प्रयोजनं, सम्बन्धः। इदं सर्वम् अनुबन्धचतुष्टयम् इति शब्देन उच्यते। अर्थात् ये ये अंशाः एकेन ग्रन्थेन समं सम्बद्धाः सन्ति ते अनुबन्धाः इत्युच्यन्ते। तान् ज्ञात्वा एव अग्रे अनुसरणं कर्तव्यम्। अतः अत्र अधिकारी नाम कः इति अवगन्तव्यम्। अधिकारी इत्यस्य एतद् ग्रन्थं पठितुं कः अधिकारी? श्लोकादयमर्थः अवगम्यते। यः वेदान्तान् पठित्वा किञ्चित् ज्ञानं प्राप्तवान् इत्युक्तौ शरीरात् अन्यः आत्मा, आत्मा परमात्मना अभिन्नः इत्यंशं यः आपाततः जानाति सः अधिकारी। विषयस्तु जीवब्रह्मैक्यं। किमर्थं नाम इदं प्रकरणग्रन्थवत् अस्माकं कृते बोधयति। प्रकरणग्रन्थश्च आकरग्रन्थस्य सदृशः भवति। अतः उपनिषत्सु यः अंशः बोध्यते स एव विचारः अस्मिन्नपि ग्रन्थे बोध्यते। अतः जीवब्रह्मैक्यं, जीवात्मनः परमात्मनश्च अभेदः अनेन ग्रन्थेन बोध्यते। अतः सः अस्य ग्रन्थस्य विषयः। एवं बोध्यबोधकभावः सम्बन्धः वर्तते। फलं तु मोक्षः एव। एतद् ग्रन्थाध्ययनेन यदि वयं परमात्मना अभेदं ज्ञातुं वस्तुतः शक्नुमः तर्हि निःश्रेयसमार्गे अस्माकं गतिः भवति इत्येव अस्य ग्रन्थस्य फलम् इति प्रथमः श्लोकः मङ्गलश्लोकः अत्र सम्पन्नः। पुनरेकवारं श्लोकं मन्दतया पठामि। भवन्तः अन्म्यूट् कृत्वा एव पठन्तु। सर्ववेदान्तसिद्धान्तगोचरं तमगोचरं गोविन्दं परमानन्दं सद्गुरुं प्रणतोऽस्म्यहम्। अत्र पदविभागः यदि यथा भवतां कष्टं स्यात् अतः तदेकदा पुनः दर्शयामि। सर्ववेदान्तसिद्धान्तगोचरं तम् अगोचरं गोविन्दं परमानन्दं सद्गुरुं प्रणतः अस्मि अहम् इति पदविभागः। सर्ववेदान्तसिद्धान्तं सिद्धान्तगोचरम् अगोचरं गोविन्दं परमानन्दं सद्गुरुं तम् अहं प्रणतः अस्मि इति श्लोकस्य योजना अथवा अन्वयः ज्ञातव्यः। इत्थं प्रथमः श्लोकः अत्र सम्पन्नः वर्तते। अग्रिमं श्लोकं प्रविशामः। अग्रिमः श्लोकः वर्तते यस्मिन् श्लोके पूर्णरूपेण समग्र विवेकचूडामणिग्रन्थेन यः अंशः अस्माकं कृते बोधयितुम् इष्टः वर्तते भगवत्पादाचार्यैः शङ्कराचार्यैः, सः अंशः अस्मिन् श्लोके संग्रहेण निरूपितः इति परमहंसाः श्री चन्द्रशेखरभारतीतीर्थस्वामिनः वदन्ति। तेषां भाष्येपि भवन्तः तद्द्रष्टुं शक्नुवन्ति। आदौ एकदा श्लोकं मन्दतया पठामि, तदनन्तरं पदविभागपूर्वकम् अर्थं पश्यामः। जन्तूनां नरजन्म दुर्लभमतः पुंस्त्वं ततो विप्रता तस्मात् वैदिकधर्ममार्गपरता विद्वत्त्वमस्मात् परम् आत्मानात्मविवेचनं स्वनुभवो ब्रह्मात्मना संस्थितिः मुक्तिर्नो शतकोटिजन्मसुकृतैः पुण्यैर्विना लभ्यते। पश्यन्तु,
अनेन श्लोकेन कथम् अस्माभिः वेदान्तमार्गे अवश्यं भवितव्यम्। मोक्षमार्गे भवनम् इत्येतत् सुलभतया न लभ्यते। अत्यन्तं कष्टेन अत्यन्तं पुण्यादिकर्माणि कृत्वा अस्माभिः अयं मार्गः प्राप्तः वर्तते इत्यंशम् अनेन श्लोकेन निरूपयन्ति। प्रथमं जन्तूनां न जन्म दुर्लभम्। जन्तुः इति शब्दः प्रयुक्तः। जन्तुः इत्यस्य प्राणिः इत्यर्थः लभ्यते। प्राणिः नाम यः प्राणनं करोति, श्वासोच्छ्वासं यो यः करोति सः सर्वोऽपि जन्तुः। अनेन जगति ये ये जीवाः सन्ति ते सर्वेपि जन्तुः इति शब्देन गृहीताः भवन्ति। तेषां सर्वेषामपि जन्तूनां नरजन्म दुर्लभम्। नरजन्म इत्युक्तौ मनुष्यस्य जन्म। बहवः प्राणिनः सन्ति। सिंहः, अन्यः मृगः, पक्षिः, व्याघ्रः, एवं मनुष्यः, मशकः, कीटः, बहवः प्राणिनः स्युः। सर्वेषु अपि जन्मसु मनुष्यस्य जन्म इत्येतदेकं यदस्ति इदम् अत्यन्तं दुर्लभं वर्तते। किमर्थम् इति यदि अवलोकयामः तत्र उपनिषत्सु अपि कश्चन विचारः उच्यते। यदि ब्रह्मप्राप्तिः सम्पादनीया, मोक्षः सम्पादनीयः, तर्हि अवश्यं मनुष्यजन्मनि स्थित्वा एव प्रयत्नः कर्तव्यः। तत उत्तरं प्रयत्नं कुर्वन्ति चेत् मनुष्यजन्मनि यथा फलं लभ्यते तथा फलं न लभ्यते, तदपेक्षया कष्टमनुभोक्तव्यं भवति इति श्रुतिः अपि निरूपयति। यदा नैष्कर्म्यसिद्ध्यादिकम् अवलोकयामः तत्र एकः श्लोकः प्रसिद्धः वर्तते। शुभैराप्नोति देवत्वं निषिद्धैः नारकीं तनुम् उभाभ्यां पुण्यपापाभ्यां मानुषं लभते वशः इति नैष्कर्म्यसिद्धौ सुरेश्वराचार्याः निरूपयन्ति। शुभैराप्नोति देवत्वं, वयं कर्माणि कुर्मः। यदि वेदान्त अंशाः अस्माभिः ज्ञायन्ते, अयं तु विचारः स्पष्टः एव अस्ति। अस्माकं यद्यत् फलम् इदानीम् अनुभूयमानमस्ति सर्वमस्माकं प्राक्तनकर्मणः फलमेव। यदा वयं कर्माणि कुर्मः तदानीं कानिचन शुभकर्माणि भवन्ति। यैः कर्मभिः परेषामपि प्रयोजनम् अथवा परस्य हानिः न भवति, तादृशं सर्वं शुभं कर्म इत्युच्यते। यथा अग्निहोत्रादिकरणं, देवपूजादिकरणं, वेदः अस्मानुद्दिश्य यद्यत् कर्तव्यं बोधयति तेषां सर्वेषामपि कर्तव्यानाम् अनुष्ठानं। यदि वयं एतेषां विषये ज्ञानं प्राप्तुमिच्छामः, भगवद्गीतां द्रष्टुं शक्नुमः। धर्म सूत्राणि येषु ग्रन्थेषु सन्ति तत्र द्रष्टुं शक्नुमः। स्मृतिग्रन्थाः अस्मान् सहकुर्वन्ति। तथा अस्माकं प्राचीनपरम्परायां यथा कर्तव्यानि कर्माणि आगतानि तेषाम् आचरणं शुभं कर्म। वेदः एव स्वयं कानिचन कर्माणि निषेधं करोति। यथा ब्राह्मणो न हन्तव्यः, न कलञ्जं भक्षयेत् इति कानिचन कर्माणि न कुर्यात् इति बोधयति। तर्हि श्रुतिः यानि कर्माणि न करोतु इति अस्मान् निरुणद्धि, तानि कर्माणि वयं कुर्मः चेत् निषिद्धानि कर्माणि कृतवन्तः इति भवति। तर्हि निषिद्धानि कर्माणि एव अशुभकर्माणि, यः अधर्मः इत्यनेन उच्यते। तथा च अधर्मं कर्म यदि करोमि, अधर्मात्मकं कर्म यदि करोमि तर्हि मम जन्म न्यूनतमं कनिष्ठतमं भवति। शुभकर्माणि करोमि चेत् देवशरीरं प्राप्नोमि, निषिद्धकर्माणि करोमि चेत् नारकीयं शरीरं प्राप्नोमि। अत्र श्लोकः मया दर्शितः वर्तते, कृपया अवलोकयन्तु। शुभैः आप्नोति देवत्वं, निषिद्धैः नारकीं तनु, उभाभ्यां पुण्यपापाभ्याम्। अस्माभिः पुण्यकर्माणि अपि समानरीत्या कृतानि, ज्ञात्वा वा अज्ञात्वा वा पापकर्माणि अपि कृतानि सन्ति।
उभयोः समत्वमस्ति इति कृत्वा मानुषं जन्म अस्माकं कृते लभ्यते। यदि वयं लघुवासुदेवमननम् इति ग्रन्थम् अवलोकयामः, तत्र इतोपि विस्तरेण अयं विचारः निरूपितः वर्तते। देवशरीरेऽपि त्रिधा विभागः भवति, मनुष्यशरीरेऽपि त्रिधा विभागः भवति, एवं तिर्यक्शरीरे कनिष्ठशरीरेऽपि त्रिधा विभागाः भवन्ति। सर्वाणि अपि कर्माणि अस्माकं गुणान् आधृत्य भवन्ति। अस्मासु सर्वेषु अपि सत्वं, रजः, तमः इति त्रयः गुणाः भवन्ति। यदा यः गुणः अधिकः भवति अथवा न्यूनः भवति, तदनुसारेण अस्माकं कीदृशं कर्म इति व्यवस्था भवति। अतः एवं बहु कर्म पूर्वकं यदा अस्माकं जन्मानि लभ्यन्ते, एवं प्राप्तेषु जन्मसु अथवा प्राप्यमाणेषु जन्मसु नरजन्म इत्येतत् अत्यन्तं दुर्लभं भवति। अतः नरजन्म प्राप्तवन्तः इति चेत् अवश्यं बहु पुण्यमेव कृतमस्ति। अस्मिन् जन्मनि स्थित्वा वयं वेदान्तविचारं ज्ञात्वा मोक्षमार्गे गन्तुं शक्नुमः इति भावनीयम्। जन्तूनां नरजन्म दुर्लभम् अतः पुंस्त्वं नरजन्म प्राप्तिरेव किं दुर्लभं तत्रापि पुंस्त्वं ततो विप्रता। कदाचित् संस्काराः अस्माकं कृते अपेक्षिताः भवन्ति। वेदाः संस्कारान् तत्र तत्र बोधयति। एतेभ्यः एवं संस्कारः देयः, एतेभ्यः एवं संस्कारः देयः। अतः तत्र विप्रत्वरूपः संस्कारः यः वर्तते, उपनयनादिः संस्कारः, तादृशसंस्कारप्राप्तिः अपि तदपेक्षया उत्कृष्टा भवति। नरजन्मप्राप्तिरेव दुर्लभा, तदपेक्षया कष्टतरं भवति विप्रत्वप्राप्तिः। केवलं विप्र अस्तु, इदानीं विप्रत्वं प्राप्तम् इति चिन्तयामः। उत्तमकुलेषु यत्र परम्परा सम्यक् परिपाल्यमाना वर्तते, तादृशेषु कुलेषु जन्म प्राप्तं। तत्र तथापि अस्माकं मनः यदि दृढं नास्ति, अस्माकं गृहीयकर्माणि वयं कर्तुं न इच्छामः। तथा च वेदः यादृशं धर्ममार्गं बोधयति, तादृशं धर्ममार्गम् अनुसर्तुं वयं तदानीं न शक्नुमः। अतः ये धर्ममार्गे रताः सन्ति ते वस्तुतः धीराः भवन्ति। वैदिकः यः मार्गः वर्तते, अस्य अनुसरणार्थमपि धैर्यमपेक्षितम्। अतः आचार्याः निरूपयन्ति, तस्मात् वैदिकधर्ममार्गपरता। धर्ममार्गपरता इत्यनेन विधिपूर्वकम् अध्ययनं, गुरुमुख उच्चारण अनूच्चारणं, ग्रन्थानाम् अध्ययनं, स्वाध्यायस्य पालनं, नित्यकर्माणि यानि सन्ति अग्निहोत्रादीनि तेषाम् अनुष्ठानं, नैमित्तिककर्माणि अपि यदि विहितानि तर्हि तेषां यागादीनाम् अनुष्ठानम्। अयं सर्वोऽपि धर्ममार्गः, वैदिकः धर्ममार्गः। वैदिकः इत्यनेन अत्र श्रुतिपूर्वकः स्मृतिपूर्वकः अपि स्वीक्रियते। इत्थम् अस्मिन् मार्गे स्थित्वा अध्ययनकरणम् अपि दुष्करम्। अतः एतादृशं सामर्थ्यं केवलं विप्रत्वापेक्षया अधिकं भवति। विद्वत्वम् अस्मात् परं यदि बहूनां वैदिकधर्ममार्गे रतिः जाता, अत्र सर्वेपि स्वकीयं कर्तव्यं कुर्वन्तः सन्ति, तत्रापि विद्वत्वम् अपि दुष्करं भवति। यतः उत्तमः गुरुः अपेक्षितः, स्वकीयव्युत्पत्तिसामर्थ्यमपेक्षितं, पूर्वतनानि कर्माणि तथा दृढानि भवेयुः। तदानीमेव विद्वत्वमपि पाण्डित्यमपि अस्माकं कृते सम्यक् लभ्यते। अस्तु, पाण्डित्यं लब्धं, तथापि अयम् आत्मा अयम् अनात्मा इति विवेचनं कष्टकरं भवति। यतः लोके लौकिकः स्वभावः अयमस्ति, बहूनां बहुत्र आत्मत्वं ज्ञायते। यदि दर्शनानि शास्त्राणि अवलोकयामः तर्हि केचन चार्वाकादयः वदन्ति शरीरमेव आत्मा इति, तत्रापि केचन अस्माकम् इन्द्रियाणि आत्मा इति वदन्ति, इतोपि केचन प्राणः, इतोपि केचन विज्ञानम्, इतोपि केचन मनः,
इति उदन्तः वदन्तः अन्ततो गत्वा चैतन्यसहितं शरीरम् आत्मा इत्यपि केचन वदन्ति। किन्तु परमसत्यं तु वर्तते देहादिभ्यः अन्यः सूक्ष्मशरीरादिभिः अपि अतिरिक्तः नित्यः शुद्धः मुक्तः तादृशः आत्मा भवति। परमात्मनि केऽपि आत्मनि केऽपि गुणाः न भवन्ति, कानि अपि कर्माणि न भवन्ति। एतेभ्यः अतिरिक्तः एव आत्मा इति अस्माकं कृते विवेकः अपेक्षितः। अयम् अनात्मा। अनात्मा नाम अयं देहः, इन्द्रियं, मनः, प्राणः, पार्श्वे विद्यमानः समग्रः विप्रपञ्चः आत्मनः सकाशात् भिन्नः। अतः अयम् आत्मा, अयम् अनात्मा इति विवेचनम् अपेक्षितम्। अग्रे यदा अवलोकयामः मोक्षमार्गे 4 साधनानि इति आचार्याः निरूपणं कुर्वन्ति। वेदान्तसारे, वेदान्तपरिभाषा इत्यादि ग्रन्थेषु अपि अयं विचारः विस्तरेण निरूपितः। तत्र प्रथमतया अस्माभिः लब्धव्यम् इदमेव। प्रथमं साधनं नाम नित्यानित्यवस्तुविवेकः। स एव अत्र आचार्यैः अनेन पदेन निरूपितः वर्तते। आत्मानात्मविवेचनम्। स्वनुभवः शास्त्राणाम् अध्ययनेन स्वस्य व्युत्पत्तिसामर्थ्याच्च अयं विचारः ज्ञायते चेदपि अस्माकम् अनुभवः कदाचित् न भवति, अहमेव ब्रह्मास्मि इति। अतः एतादृशः अनुभवः अपि दुष्करः, दुर्लभः। एतादृशम् अनुभवं लब्धुं महान् प्रयत्नः कर्तव्यः। श्रवणं, मननं, निदिध्यासनं कर्तव्यं। समाधिस्थाने विद्यमानं योगाङ्गादीनाम् 8 योगाङ्गानां यमनियमासनादीनाम् अनुष्ठानं कर्तव्यं। तर्हि तथा महता प्रयासेन अयम् अनुभवः सत्तानिश्चयात्मकः आत्मसाक्षात्कारः जायते। यदा आत्मसाक्षात्कारो भवति तदनन्तरं ब्रह्मात्मना संस्थितिः भवति। तदानीं वयम् अहं रामः, अहं कृष्णः इति अस्माकं नामव्यवहारः न भवति। अहं कर्ता, अहम् एतादृशं कार्यं करोमि, अतः एतादृशस्य कार्यस्य फलं यदस्ति तदहमेव भुञ्जे इति अपि व्यवहाराः न भवन्ति। आत्मनि कोऽपि हानिं कर्तुं न शक्नोति, आत्मनः घातं कर्तुं न शक्नोति इत्यादि विचाराः यदा दृढाः भवन्ति, आत्मविषयकं अनुभवरूपं ज्ञानं यदा भवति तदानीं ब्रह्मात्मना संस्थितिः। ब्रह्मरूपेण अहं तदानीं स्वयं ब्रह्म भवामि। अतः एषा ब्रह्मात्मना संस्थितिः एव मुक्तिः, मोक्षः इति उच्यते। यदि अत्र अस्य श्लोकस्य भाष्यम् अवलोकयामः तत्र स्वामिनः निरूपयन्ति ब्रह्मात्मना संस्थितिः मुक्तिः इत्यनेन वासनाक्षयः मनोनाशः एतद्वयमपि अपेक्षितम्। वासनाक्षयः इत्यस्य जागृत्काले इत्युक्तौ व्यावहारिकप्रपञ्चे अस्माकं बहुविधकर्मणाम् आचरणं भवति। कदाचिदहं प्रथमतया यदा अवलोकयामः पुत्रः, भ्राता अथवा अनुजः, कदाचित् भगिनी, माता, अग्रे अहमेव पिता, अहं पितामहः, इत्थं बहूनि पात्राणि एकेन एव मया ओढव्यानि भवन्ति। तत्र सर्वेषु अपि पात्रेषु यानि कर्माणि मया क्रियन्ते तैः कर्मभिः जनितः संस्कारः मम मनसि दृढः भवति। अतः नित्यं पूजाकरणकाले वा ध्यानकाले वा बहुधा एते संस्काराः पुनः पुनः अस्मान् पीडयन्ति। अतः यदा ब्रह्मात्मना स्थितिः भवति तदानीम् एतेषां संस्कारः एव वासना इति शब्देन अत्र विवक्षितः। एतेषां सर्वेषामपि नाशः अपेक्षितः। एतादृशैः संस्कारैः सहितम् अस्माकम् अन्तःकरणं यदस्ति इदमपि पूर्णरूपेण नष्टं भवेत्। किमर्थम् आचार्याः इदं वदन्ति नाम यावत्पर्यन्तम् अन्तःकरणं भवति तावत्पर्यन्तमपि अहं जीवः, मम नाम एतत्,
अहम् अस्य भ्राता, अहमस्य पिता, अयं मम पुत्रः, एते मम बान्धवाः इति अयम् अहम् एते मम इति अहङ्कारात्मकः अहङ्कारः ममकारश्च भवति। यावत्पर्यन्तम् इदं द्वयं भवति वयं संसारे एव भवेम। अतः मनोनाशः वासनानाशश्च एतद्द्वयमपि अपेक्षितम्। अनन्तरं वासनानाशः मनोनाशः इति उक्त्वा मुक्तेः स्वरूपं तत्र चन्द्रशेखर भारतीतीर्थस्वामिनः निरूपयन्ति। परिच्छेदत्रयशून्यत्वरूपब्रह्मत्वम् इति। अत्र यदा वयं ब्रह्मणः अभिन्नाः इति न जानीमः तदानीम् अस्माकं व्यवहारः भवति। अहम् एतन्नाम, अहम् अस्मिन् देशे वर्ते, उदाहरणार्थम् अहं भारते अस्मि, अहं कर्णाटकेषु अस्मि, अहं मध्यप्रदेशेषु अस्मि इति अस्माकं देशतः परिच्छेदो भवति। अहम् अत्र अत्र एतस्मिन् देशे वर्ते, अथवा देशः इत्यनेन अस्माकं शरीरमपि स्वीकर्तुं शक्नुमः। एतत् शरीरेण अहम् अवच्छिन्नः इति अस्माकं व्यवहारः भवति। कालः, अहम् अस्मिन् काले आसम्, अस्माकं नियतः व्यवहारः नाम अस्माकं जन्म अस्मिन् दिनाङ्के जातम्, अस्माकं मरणमेवम्। इत्थम् अस्माकं कालतः अपि परिच्छेदः भवति। वस्तुतस्तु अस्ति एव, अहं मत्यक्त एतत् शरीरं त्यक्त विहाय अन्येभ्यः सर्वेभ्यः अन्यः एव। अहम् एतद् वस्तु न, अहम् ईश्वरः न, अहम् एषः एव इति अस्माकं देशतः, कालतः, वस्तुतः इति त्रयः अंशाः परिच्छेदकरूपाः भवन्ति। तैः परिच्छेदैः वयं सर्वदापि बद्धाः भवेम। अतः मोक्षः इति यदा अस्माभिः लभ्यते तदानीम् एते अंशाः न भवेयुः इति स्पष्टतया निरूपणं कुर्वन्ति। देशः, कालः, वस्तु एतैः परिच्छेदैः रहितत्वं तादृशं ब्रह्मत्वमेव मोक्षशब्देन विवक्षितम्। अतः एतादृशी मुक्तिः एव अत्यन्तम् उत्कृष्टा वर्तते, अत्यन्तं दुर्लभा च वर्तते। इदं शतकोटिजन्मसु कृतैः पुण्यैः विना न लभ्यते। पश्यन्तु, संस्थितिः मुक्तिः न इत्यस्य अन्वयः अन्ते कर्तव्यः। शतकोटिजन्मसु केवलम् एकं जन्म नालं भवति, जन्मद्वयं नालं भवति, शतं जन्मानि नालं भवन्ति, लक्षशः किं कोटिशः, आचार्याः वदन्ति शतकोटिजन्मसु तावन्ति जन्मानि अपेक्षितानि, यतः अस्माकं कर्माणि तावन्ति सन्ति, अस्माकं संसारः अपि अनादिः। अतः यावदपि पुण्यं कर्म क्रियते तावत् न्यूनमेव। यदि वयं नरजन्म प्राप्तवन्तः तत्रापि सम्प्रदायसहिततया अस्माकं व्यवहारः अस्ति, तर्हि एतादृशं जन्म यदि लब्धम्, एतज्जन्मपूर्वकं सम्यक् अनुष्ठानादिकं कृतं, ग्रन्थानाम् अध्ययनं कृतं, तैः विचारैः अस्माकम् आत्मा अयम् अनात्मा अयमिति विवेकः जातः। विवेकानन्तरम् अस्माकम् अनुभवोऽपि यदा भवति, गुरोः अनुग्रहाच्च अहं ब्रह्मास्मीति च यदा भवति, तादृशी मुक्तिः शतकोटिजन्मसु पुण्यानि कर्माणि यानि कृतानि तैः विना न लभ्यते। अतः यावत्पर्यन्तम् अद्वैतात्मकः भावः अस्मासु नास्ति तावत्पर्यन्तं फलं किमपि अनिच्छन्तः कर्माणि कुर्युः। पुण्यकर्माणि, वेदविहितानि कर्माणि, विशेषेण नित्यकर्माणि कुर्युः। तानि कर्माणि कुर्वन्तः पुण्यम् अदृष्टम् अर्ज्यते। तददृष्टं किं करोति इति चेत्, यथा अस्माकं कृते उत्तमः गुरुः, परमगुरुः लभ्येत, यथा भगवत्पादाचार्याणां कृते श्रीगोविन्दाचार्याः लब्धाः, तथा उत्तमाः आचार्याः अस्माकं कृते यथा लभ्येरन् तथा तददृष्टं कार्यं करोति। तेन कारणेन अस्माकं कृते वेदान्तानां तत्त्वम् इदमेव इति अवगन्तुम् अवकाशः लभ्यते। तस्मात्
सम्यक् अनुष्ठानादिकं कुर्वन्तः किन्तु तत्फलम् अनिच्छन्तः वेदान्तानां तात्पर्यज्ञानेन आत्मानात्मविवेकं प्राप्नुयुः तस्य अनुभवं च प्राप्नुयुः तदनन्तरं च मुक्तिः लभ्यते इति बोधयितुम् आचार्याः इमं श्लोकं रचितवन्तः। अनेन श्लोकेन अग्रे ये विचाराः निरूप्यन्ते तं सर्वमपि अंशं सूक्ष्मरूपेण योजयित्वा विवेकचूडामणिरूपं ग्रन्थं निरूपयन्ति। कदाचित् ये शास्त्रज्ञाः सन्ति तेषां व्यवहारकाले एवं विचारः आगच्छेत्। विवेकः इति शब्दस्य भेदेन ज्ञानम् इति अर्थः। अद्वैतवेदान्तविचारे आचार्यैः किमर्थं विवेकः इत्युक्तौ भेदः इति उच्यते? विवेकचूडामणिः भेदः इति अर्थः वा इति केषाञ्चन शङ्का स्यात्। अतः अत्र तथा चिन्तनं न कर्तव्यं। विवेकः इत्यनेन आत्मानात्मविवेकः विवक्षितः। तादृशम् अंशं बोधयितुम् अयं ग्रन्थः चूडामणित्वेन रूपेण, यथा चूडामणिः प्रकाशते, आलोकं प्रकाशं दर्शयति ददाति, तद्वत् अस्माकं वेदान्तमार्गे शास्त्रमार्गे अयमपि ग्रन्थः तादृशं प्रकाशं यच्छति, अस्माकम् अध्ययनं सुकरं भवतु इति। इत्थम् अद्य प्रथमे दिने, कार्यशालायाः प्रथमे दिने मङ्गलश्लोकं द्वितीयञ्च श्लोकञ्च पाठयित्वा विरमामि। मङ्गलं पठामि। सर्ववेदान्तसिद्धान्तगोचरं तमगोचरं गोविन्दं परमानन्दं सद्गुरुं प्रणतोऽस्म्यहम्।